श्रीहनुमद्रक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम्
उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं
भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् ऊर्ध्वद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् ऊर्ध्वद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् ऊर्ध्वद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम्
उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे वामीकरे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कम् ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयम् पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकम् दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्धदादित्यशङ्काशमुदारभुजविक्रमम् कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम् श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोभर्यां कलये मारुतात्मजम् वामहस्ते महाकृच्छ दशास्य करमर्दनम् उद्धद्वीक्षणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। इति हनुमान् रक्षास्तोत्रं सम्पूर्णम्।